ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तत् स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र परिभाषाप्रकरणे वयं भवामः। दशमः पाठः गतपाठः अस्माकम् अस्य प्रकरणस्य प्रवृत्तः। तत्र अस्माभिः स्थानेन्तरतमः इति सूत्रस्य उदाहरणानि पठितानि। तत्रापि स्थानेन्तरतमः इत्यत्र यत् चतुर्विधम् आन्तर्यम् उच्यते तस्मिन् स्थानार्थगुणप्रमाणरूपे चतुर्विधे आन्तर्ये अस्माभिः अर्थकृत आन्तर्यस्य नाम गतपाठे तु अस्माभिः तत्र गुणकृत आन्तर्यस्य अपि च प्रमाणकृत आन्तर्यस्य उदाहरणानि दृष्टानि। तत्र गुणशब्देन प्रयत्नः व्यवह्रियते, तत्रापि बाह्यप्रयत्नः गुणशब्देन अत्र व्यवह्रियते। अत्र विद्यमानः गुणः अदेङ्गुणः इत्यत्र उक्तः गुणः न। एवञ्च शब्देन च तत्र एकद्विमात्रादिपरिमाणं गृह्यते इति तत्र गुणपक्षे अस्माभिः वाग्घरिः इत्यादिषु तत्र झयोः अन्यतरस्याम् इति सूत्रमादाय पूर्वसवर्णविधिः दृष्टः। पूर्वसवर्णविधौ कर्तव्ये तत्र आन्तरतम्य बाह्यप्रयत्नानादाय आन्तरतम्यपरीक्षा कृता। तत्र गकारः पूर्वसवर्णत्वेन न लभ्यते इति कृत्वा तत्र गकारः यस्मिन् वर्गे वर्तते, गकारस्य अन्ये ये सवर्णिनः वर्तन्ते तेषु तत्र घकारः एकः लभ्यते, यस्य तत्र बाह्यप्रयत्नसाम्यं हकारेण सह भवति। अतः सः घकारः एव अस्य हकारस्य स्थाने आगत्य तिष्ठति। अतः तत्र वाग्घरिः इत्यादीनि रूपाणि सिद्ध्यन्ति। एवमेव वयं तत्र उकालोज्झ्रस्व अच्छह्रस्व अध्रस्व तत्रापि एवमेव चिन्तनं कर्तव्यं। तद्भवन्तः अत्रत्यं विषयम् अवगतवन्तः सन्ति एव, अतः तत्र भवताम् अवगमनं भविष्यत्येव। एषः विषयः पठितः। तदनन्तरं प्रमाणतः आन्तर्यस्यापि उदाहरणं दृष्टम्। अदथोसेर्दादुदोमः इति तत्र ह्रस्वस्य उकारस्य नाम ह्रस्वस्य उकारः दीर्घस्य च ऊकारः भवति इति तत्र अस्माभिः अमुष्मयि अमूभ्याम् इति रूपद्वयमादाय चिन्तनं कृतम् इति एतावान् विषयः अस्माभिः गतपाठे पठितः। एवञ्च तत्र सूत्रे यत् चतुर्विधम् आन्तर्यम् उक्तं तत् चतुर्विधम् आन्तर्यम् इत्थम् अस्माभिः गतपाठद्वये पठितम्। इदानीम् अग्रे कश्चन विचारः आरब्धः। तत्र अस्माभिः अग्रिमायाः परिभाषायाः पठनाय अपेक्षितयोः द्वयोः रूपसिद्धिः गत उदाहरणे कृता। चेता इति स्तोता इति तत्र चीय चयने इति धातोः त्रिचि प्रत्यये सति चेता इति रूपं भवति इति पठितं। ततः ष्टूयस्तुतौ इति धातोः त्रिचि परतः स्तोता इति रूपं भवति। तत्र ची तृ स्तु तृ इत्यवस्थायां तत्र सार्वधातुकार्धधातुकयोः इत्यनेन सूत्रेण गुणः कृतः। अतः चि इत्यस्य एकारः स्तु इत्यस्य च ओकारः अत्र लब्धः। अतः चेता स्तोता इत्यादीनि रूपाणि सिद्धानि। समीचीनम्। एवञ्च
नाम चेतास्तोता इति रूपद्वयं साधितानि अस्माभिः अत्र, परन्तु तत् किमर्थम् अस्ति, तत्र तु विषयः भिन्नः एव वर्तते। इत्येतावान् विषयः अस्माभिः गतपाठे पठितः। पङ्क्तेः समन्वयनं तु कर्तव्यम् अस्ति, नाम अग्रिमायाः परिभाषायाः पठनाय अवतरणिकारूपा या पङ्क्तिः वर्तते तस्याः समन्वयनं तु अधुना करिष्यते। एवञ्च 11 पाठः परिभाषाप्रकरणस्य अयम् आरब्धः भवति। ओम् तर्हि किं कथयति, नन्वेवमपि इत्यतः पश्यन्तु। नन्वेवमपि चेता स्तोता इत्यत्र इकारस्य उकारस्य च, नाम चेता इत्यत्र इकारस्य, स्तोता इत्यत्र उकारस्य च सार्वधातुकार्धधातुकयोः इति गुणः भवन्। नाम अत्र जायमानः गुणः प्रमाणतः आन्तर्यवान् अकारः कुतः न स्यात्, एवं किल। अकारः कुतः न भवति, नाम तत्र अस्माभिः चतुर्विधम् आन्तर्यं पठितम्। आन्तर्यं नाम सादृश्यं, स्थानकृतान्तर्यम्, अर्थकृतान्तर्यम्, एवञ्च गुणकृतान्तर्यं, प्रमाणकृतान्तर्यञ्च। चेता स्तोता इत्यत्र चि इत्यत्र विद्यमानः यः इकारः, तस्य स्थाने एकारः केन क्रियते इति चेत् सार्वधातुकार्धधातुकयोः इत्यनेन क्रियते, सत्यं। तत्रापि इको गुणवृद्धिः इति परिभाषा उपतिष्ठते, सः तु विषयः अस्माकं ज्ञातपूर्वः एव। परन्तु अत्र कः विषयः प्रचलति नाम, अत्र सार्वधातुकार्धधातुकयोः इत्यनेन कः क्रियते, गुणः क्रियते। कस्य, इकारस्य स्थाने, चेता इत्यत्र इकारस्य स्थाने। गुणः कः इति चेत् अ ए ओ, अत्र विद्यमानः गुणः भिन्नः, अदेङ्गुणः इत्येव। चतुर्विध आन्तर्ये विद्यमानः गुणः भिन्नः बाह्यप्रयत्नार्थे, सः नात्र अधुना ग्राह्यः। अतः कः शब्दः कस्मिन् अर्थे व्यवहृतः शास्त्रे इति सम्यक्तया अस्माभिः उपस्थितया बुद्ध्या चिन्तनीयं भवति, ततः विषयः स्पष्टः जायते। भवतु। एवं तर्हि अत्र इकारस्य गुणः भवतु इत्युक्तं। गुणः कः, अ ए ओ। तयोः एकारः अस्य इकारस्य स्थाने कुतः आगच्छति, प्रमाणकृत आन्तर्यात् अकारेणैव खलु आगन्तव्यं, वा न वा? अकारेण एव किल आगन्तव्यं, यतः चि त्रि इत्यवस्थायां चि इत्यत्र विद्यमानः यः इ वर्णः, तस्य परिमाणं कियत्, नाम तस्य प्रमाणं कियद्वर्तते इति चेत् एकमात्राकालिकत्वं वर्तते। एवं तर्हि गुणवर्णे अपि एकमात्राकालत्वं कस्य वर्तते इति चेत् अकारस्य एव वर्तते, एकारस्य तु नास्ति, ओकारस्यापि नास्ति। कुतः, एकारः भवति दीर्घः, ओकारः अपि भवति दीर्घ एव। तर्हि एकारः, ओकारो वा कुतः नागच्छति, न एकारः तर्हि कुतः आगच्छति, अकारः एव तत्र अकारेण खलु आगन्तव्यं। यद्यपि सत्यम् एकारः एव आगच्छति, अकारः आगन्तुं न शक्नोति। अकारः यदि स्यात् तर्हि तु चता इति रूपं स्यात्। एवमेव स्तोता इत्यपि न स्यात्, स्तता इति स्यात्। परन्तु प्रयोगः चता इति अपेक्षितः वा, चेता इति अपेक्षितः वा, अथवा स्तोता इति प्रयोगः अपेक्षितः वा, अथवा तत्र स्तता इति रूपम् अपेक्षितं वा इति चेत् नैव, चेता स्तोता इत्येव अपेक्षितम्, आगन्तव्यम् एकारेण एव। परन्तु एतावता अस्माभिः चतुर्विधं यदा आन्तर्यं पठितं, तत्र प्रमाणतः आन्तर्ये स्वीकर्तव्ये तत्र ह्रस्वमात्राकालिकः यः इकारः चेता चि तृ इत्यत्र, तत्र इकारस्य स्थाने एकारः कुतः न भवेत् इति पृच्छ्यते। एवमेव उकारः एकमात्राकालिकः, गुणवर्णात् तत्र गुणवर्णाः त्रयः, तेभ्यः त्रिभ्यः वर्णेभ्यः तत्र एकः ह्रस्वमात्राकालिकः अस्य उकारस्य स्थाने कुतः न स्यात्, न वा? स्तता इति स्यात्। तर्हि नाम प्रमाणतः आन्तर्यम् अस्ति खलु, आन्तर्यं नाम सादृश्यं, प्रमाणतः सादृश्यम् अस्ति एव खलु, अतः सः कुतः न स्यात् इति। अतः उच्यते, किम् उच्यते,
यत्रेति गच्छन्तु मूले काचित् परिभाषा अतीव मुख्या किमुक्तं यत्रानेकविधमान्तर्यं तत्र स्थानतान्तर्यं बलीयः इति तस्याः परिभाषायाः पदच्छेदं पश्यन्तु। यत्र इति अव्ययपदं भवति, अनेकविधम् इति प्रथमान्तं पदं भवति, आन्तर्यम् इति प्रथमान्तं भवति। आन्तर्यम् इत्यस्य विशेषणपदं भवति किम्? अनेकविधम् इति। अनेका विधा अस्ति यस्य आन्तर्यस्य तद् आन्तर्यम् अनेकविधम् आन्तर्यं। समीचीनम्। अनेकविधं चैतत् आन्तर्यं च नैव समासस्तु नास्ति एव। अनेकविधम् इति पृथक् पदं वर्तते, आन्तर्यम् इति च पृथक् पदं वर्तते। अतः यत्र अनेकविधम् आन्तर्यं तत्र स्थानतः आन्तर्यं बलीयः भवति। नाम स्थानतः आन्तर्यं नाम सादृश्यं यद् भवति तद् बलीयः भवति, नाम बलवद्भवति इत्यर्थः। तर्हि अत्र चेतास्तोता इत्यत्र प्रमाणतः इकारः प्राप्यमाणः वर्तते चीतृ इत्यत्र। प्रमाणसाम्यादेव तत्र अकारः क्षन्तव्यः। चीतृ इत्यत्र कः प्राप्यमाणः अस्ति? अकारः। एवमेव स्तूतृ इत्यत्र कः प्राप्यमाणः अस्ति? अकारः। कस्य स्थाने? उकारस्य स्थाने। इति एकम् आन्तर्यं प्राप्नोति। नाम इति एकः वर्णः अत्र प्राप्यमाणः वर्तते इकारस्य ओकारस्य च स्थाने। उभयत्र तत्र स्थानसाम्यात् एकारः अपि एकत्र एकारः अपि प्राप्यमाणः वर्तते, अपरत्र ओकारः अपि प्राप्यमाणः वर्तते। एवं किल? यतः इकारस्य उच्चारणस्थानं किम्? इकारस्य उच्चारणस्थानं इचु यशानां तालु। गुणवर्णे तालु इति उच्चारणस्थानं कस्य इति चेत् पूर्णतया तु कस्य न, परन्तु एकः वर्णः तस्य वर्तते। कः? एकारः। एदैतोः कण्ठतालुः इति खलु उच्यते। अतः एकारः यः तत्र वर्तते तस्मिन् तालुधर्मः वर्तते वा न वा? अतः अत्र द्विविधम् आन्तर्यम् अत्र प्राप्तं वर्तते। एकं प्रमाणतः आन्तर्यम्, एकञ्च स्थानतः आन्तर्यम्। समीचीनं। प्रमाणतः तत्र अकारः एव प्राप्तः भवति, स्थानतः तत्र एकारः प्राप्तः भवति। यद्यपि एकारेण सह नाम एकारस्य अतिरिक्तम् उच्चारणस्थानं वर्तते, तद्विषये अग्रे अचिरेण एव वक्ष्यते, परन्तु यत्किञ्चित् वा उच्चारणस्थानसाम्यम् अस्ति एव। तत्र स्थानीयः वर्तते इकारः, तस्य यदुच्चारणस्थानं वर्तते तदुच्चारणस्थानं तु समग्रतया अस्मिन् एकारे अस्ति एव खलु, वा न वा? एवमेव ओ इति वर्णः यः वर्तते तत्रापि नाम स्तूतृ इत्यवस्थायाम् उ यः वर्णः वर्तते तत्रापि नाम एवमेव आन्तर्यद्वयस्य सादृश्यद्वयस्य प्राप्तिः जाता। अकारस्य नाम एकमात्राकारिकत्वेन अकारस्यापि प्राप्तिः वर्तते। अपि च स्थानसाम्यवशात् उकारस्य उच्चारणस्थानं किम्? उपपदमानीयानाम् ओष्ठौ उच्चारणस्थानं भवति। एवमेव तत्र गुणवर्णेषु कः तादृशः यस्य ओष्ठौ अपि उच्चारणस्थानं भवति इति चेत् तत्र ओ इति अस्ति। ओदौतोः कण्ठोष्ठम् इति खलु उच्यते। अतः ओष्ठस्थानधर्मः ओष्ठोच्चारणस्थानधर्मः ओकारस्यापि वर्तते। अतः स्थानकृतप्रामाण्यवशात् अत्र ओ वर्णः प्राप्यमाणः अस्ति उकारस्य स्थाने। स एव अपेक्षितः, परन्तु सः एव न प्राप्यमाणः वर्तते। प्रमाणकृत आन्तर्यवशात् अत्र एषः कः अकारः अपि प्राप्यमाणः वर्तते। एवं तर्हि उभयत्रापि क्व चेता इत्यत्रापि स्तोता इत्यत्रापि। चेता इत्यत्र मूलावस्थायां चीतृ इत्यत्र
प्रमाणकृत आन्तर्यात् अकारः अपि प्राप्यमाणः वर्तते, स्थानकृत आन्तर्यात् एकारः अपि प्राप्यमाणः वर्तते। एवमेव स्तु तृ इत्यवस्थायां स्तु इत्यत्र उकारस्य स्थाने प्रमाणकृत आन्तर्यात् अकारः प्राप्यमाणः वर्तते, अपि च स्थानकृत आन्तर्यात् ओकारः अपि प्राप्यमाणः वर्तते। परन्तु उभयत्रापि कश्चन एकः एव खलु अपेक्षितः। युगपद्वयोः तु प्रवृत्तिः भवितुं नार्हति, एकस्यैव कस्यचित् प्रवृत्तिः भवितुम् अर्हति इति चेत् तर्हि एतादृश अनेकविध आन्तर्ये प्राप्ते सति तत्र कस्य आन्तर्यस्य अङ्गीकारः भवतु, कस्य आन्तर्यस्य परित्यागः भवतु, तदर्थम् एषा परिभाषा का। यत्र अनेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः। एवञ्च अत्र अनेकविधम् आन्तर्यम् अत्र प्राप्तं। चीत्रि इत्यत्र अ इति अपि च ए इति अनयोः द्वयोः स्थानप्रमाणकृत आन्तर्ये इति स्थानकृत आन्तर्ये प्रमाणकृत आन्तर्यवशाच्च वर्णद्वयस्य प्राप्तिः जाता। तत्र स्थानतः यद् आन्तर्यं वर्तते तस्य एव बलीयस्त्वं भवति, प्रमाणकृत आन्तर्यवतः तु निवृत्तिः भवति। अतः प्रमाणकृत आन्तर्यवशात् यः अकारः अत्र इकारस्य स्थाने प्राप्यमाणः आसीत् तस्य तु निवृत्तिः जायते। परन्तु यः तत्र स्थानधर्ममादाय स्थानतः यस्य आन्तर्यं प्राप्तम् एकारस्य तस्य एव अत्र प्रवृत्तिः भवति। अतः इकारस्य स्थाने एकारः एव भवति। अतः चेतृ चेता इति रूपं सिद्धं भवति। एवमेव स्तोता इत्यत्रापि अत्रापि प्रमाणकृत आन्तर्यस्य प्राप्तिः आसीत्, आन्तर्यत्वात् अकारस्य प्राप्तिः आसीत्, परन्तु स्थानकृत आन्तर्यत्वात् ओकारस्यापि प्राप्तिः अस्ति इति कृत्वा स्थानकृत आन्तर्यस्य एव बलीयस्त्वात् एतया परिभाषया तस्य एव बलीयस्त्वात् ओकारः एव प्राप्तः भवति, अकारस्तु निवृत्तः भवति। अतः स्तोता इति रूपं तत्र सिद्धं भवति। अतः अस्माभिः यत्र कुत्रापि एतादृशी स्थितिः दृश्यते, नाम यत्र अनेकविधमान्तर्यं प्राप्तं भवति तर्हि तत्र स्थानत एव आन्तर्यस्य बलीयस्त्वम् अस्माभिः प्रतिपादनीयम् इति। इतः अग्रे कश्चन अत्र विचारः अस्ति, परन्तु इतः पूर्वम् अहं यत्र अनेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इत्यस्य एकम् उदाहरणम् अत्र अनुक्तमपि उदाहरणं, यद्यपि तस्य अपेक्षा नास्ति, परन्तु भवताम् इतोपि संज्ञानार्थम् इतोपि वदन्नस्मि, सारल्यार्थम् इतोपि वदन्नस्मि। उदाहरणमस्ति सुध्युपास्यः इति। तत्र स्थितिः कथं, सुधी उपास्यः। सुधी इत्यत्र धकारात् परः वर्तते ईकारः, सः वर्तते दीर्घः। दीर्घस्य मात्रा द्वयम् इति भवति परिमाणम्। अतः तत्र इकः यणचि इको यणचि इत्यनेन सूत्रेण भाव्यं। तत्र इकः स्थाने यण स्यात् अचि इति तस्य सूत्रार्थः। इदानीं सुधी इत्यत्र विद्यमानः यः ईकारः तस्य ईकारस्य स्थाने तत्र प्रमाणकृत आन्तर्यसाम्यात् अथवा प्रमाणतः आन्तर्यात् चत्वारः अपि अणवर्णाः प्राप्ताः भवन्ति। कथं, प्रमाण अर्थात् एकद्विमात्रा कालः इति। कथं प्रमाणकृतसाम्यं भवति यणासः कस्य, अस्य ईकारस्य इति चेत् तत्र ईकारः इत्यत्र मात्राद्वयं, दीर्घस्य मात्राद्वयं भवति। चतुर्णां यणाम् आहत्य मात्राद्वयं भवति। यणः कति वर्तन्ते, चत्वारः। केते, य व र ल इति। इमानि सर्वाणि कानि वर्तन्ते इति चेत् व्यञ्जनानि वर्तन्ते। व्यञ्जनस्य अर्धा मात्रा भवति, अर्धं नाम मात्रार्धं भवति कस्य, व्यञ्जनस्य। नाम एकं व्यञ्जनं एकव्यञ्जनः एकमात्रा कालः भवति, एकमात्रा कालिकः भवति इति। अतः अर्धा मात्रा यकारस्य, य इत्यस्य, अर्धा मात्रा व इत्यस्य, तत्र अर्धम् अर्धम् एकं सम्पन्नं, नाम एका मात्रा सम्पन्ना। पुनः अर्धा मात्रा रेफस्य, सार्ध एकमायातं, पुनः अर्धा मात्रा ल इति वर्णस्य। अतः आहत्य मात्राद्वयं सञ्जातं। तर्हि द्वयात्मकः कालः वर्तते एतेषां चतुर्णामपि यणवर्णानाम् आहत्य।
अतः एते चत्वारः अपि प्राप्ताः भवन्ति। कस्य स्थाने? सुधि उपास्य इत्यत्र ईकारस्य स्थाने। परन्तु चत्वारः अपि एते अभीष्टाः वा? न खलु। चत्वारः अपि एते यदि स्यात् तर्हि तु सूध्यरलव सूध्यरलव उपास्यः इति अनिष्टः प्रयोगः स्यात्। एषु कश्चन एकः एव अपेक्षितः इति चेत् कः? यस्य स्थानसाम्यत्वं वर्तते। तर्हि तत्र वयं पश्यामः ईकारस्य उच्चारणस्थानं दीर्घस्य तालु, अपि च तत्र इदं यद्वर्तते अस्माकं यणवर्णेषु यः वर्तते यवर्णः तस्य च उच्चारणस्थानं तालु भवति। इचुयशानां तालु इति तत्र निर्देशबलात्, शिक्षासूत्रबलात्। अतः अत्र नाम यकारः एव आगच्छति, अन्यत्रयः निवृत्ताः भवन्ति। कुतः? यत्रानेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इति नियमात्। तर्हि अत्र प्रमाणकृतान्तर्यम् एकमान्तर्यं प्राप्तं, द्वितीयमान्तर्यं स्थानकृतान्तर्यं प्राप्तम्। आन्तर्द्वये प्राप्ते सति कस्य आन्तर्यस्य प्रवृत्तिः भवतु? नाम किम् आन्तर्यमादाय कस्य वर्णस्य प्रवृत्तिः भवतु इति चेत् तत्र उच्यते यत् यत्र नाम यत्रानेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः। अतः स्थानतः आन्तर्यं भवति यकारेण सह एव। अतः सः यकारः एव अत्र ईकारस्य स्थाने अपि आगच्छति। अतः सुधय उपास्यः मेलनेन सुध्युपास्यः इति प्रयोगः सिद्धः भवति इति। यत्रानेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इति इत्यस्याः परिभाषायाः तत्र द्वितीयम् इदम् उदाहरणं मया अत्र भवतां पुरतः अधिकस्पष्टतायै उपस्थापितं। चेता स्तोता इत्यत्रापि साक्षात् एतादृशः एव विचारः वर्तते। अतः एव तत्र यत्रानेकविधमान्तर्यम् इति परिभाषया आगत्य नियमनं क्रियते। अस्तु, इदानीं वयं पुनः पुस्तके यः विचारः उक्तः तं विचारं प्रविशामः। क्व? इकारस्य उकारस्य च तत्र एकारः ओकारः एव तत्र भवति आदेशः। तच्च उक्तं यत्रेति। तदनन्तरं किमुक्तं पङ्क्तौ पश्यन्तु। तेन इकारस्य एकारः नाम चेता इत्यत्र चीतृ इत्यवस्थायाम् इ इत्यस्य स्थाने एकारः, उकारस्य ओकारश्च स्तोता इत्यत्र स्तु इत्यत्र उकारः यः वर्तते तस्य स्थाने ओकारः, ओकारश्च गुणः भवति नाम गुणवर्णत्वेन आगच्छति। कुतः? स्थानसाम्यात् नाम स्थानसाम्यं भवति इति कृत्वा। समीचीनम्। अतः तत्र नाम अग्रे किमुक्तं? न त्वकारः स्थानभेदात्। अकारस्तु न भवति। कुतः? स्थानभेदः वर्तते। यतः इकारस्य उच्चारणस्थानं तालु, उकारस्य उच्चारणस्थानं ओष्ठौ, अकारस्य तु उच्चारणस्थानं कण्ठः। अतः अकारः तु न भवति। प्रमाणकृतान्तर्यं च अत्र न स्वीक्रियते। कुतः? यत्रानेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इति परिभाषया स्थानतः आन्तर्यस्य बलीयस्त्वात् इति। ततः परम् अत्र कश्चन विचारः अस्ति। कथयति अग्रे। किं कथयति? अस्माभिः पूर्वं तत्र तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रपठनवेलायां यत्किञ्चित् स्थानसाम्यं ग्राह्यं वा अथवा यावत् स्थानसाम्यं ग्राह्यं वा इति विचारः कृतः आसीत्। तत्र च उक्तं यावत् स्थानसाम्यमेव ग्राह्यं, यत्किञ्चित् स्थानसाम्यं नैव ग्राह्यम् इति। तादृशशङ्कायां जातायाम् अत्र कश्चन तत्र शास्त्रार्थः विधीयते। नाम अत्र मूलवर्णः यः वर्तते नाम यस्य स्थाने आदेशः कर्तव्यः वर्तते धातोः मध्ये विद्यमानस्य इकारस्य वा उकारस्य, चि इत्यत्र इकारः, अस्तु इत्यत्र उकारः, तर्हि अत्र किं कर्तव्यमिति चेत्
नाम अत्र अत्र यथा यावदुच्चारणस्थानम् इकारस्य वर्तते तावदेव उच्चारणस्थानं तत्र तस्य स्थाने यः वर्णः आगच्छन्नस्ति तस्य भवेदेव किल, परन्तु तथा नास्ति। अत्र तु इकारस्य उच्चारणस्थानं चेता इत्यत्र इकारस्य उच्चारणस्थानं वर्तते कण्ठः। यः तस्य स्थाने आयाति एकारः तस्य तु केवलः क्षन्तव्यः तालु इति कस्य इकारस्य। तस्य इकारस्य स्थाने यः आगच्छति एकारः तस्य तु केवलः उच्चारणस्थानं केवलं तालु इत्येव नास्ति खलु, कण्ठतालुमान् अस्ति सः एकारः। एवमेव स्तोता इत्यत्रापि तथैव उपूपद्मानीयानाम् ओष्ठौ, तत्र ओष्ठौ इति उच्चारणस्थानम् अस्ति इति उच्यते, परन्तु तस्य स्थाने स्तु इत्यत्र उकारस्य स्थाने आगच्छति यः ओकारः तस्य उच्चारणस्थानं केवलम् ओष्ठम् इत्येव नास्ति खलु, ओदौतोः दन्तोष्ठम् एवं किल, ओदौतोः कण्ठोष्ठं, दन्तोष्ठं न कण्ठोष्ठं, तत्रापि कण्ठस्य उच्चारणस्थानाधिक्यम् अस्ति एव खलु। अतः कथम् अस्य इकारस्य स्थाने एकारः अथवा उकारस्य स्थाने ओकारो वा, तादृशशङ्का अत्र उपस्थाप्यते। पश्यन्तु, न च इकारेण एकारस्य उकारेण ओकारस्य च कथं स्थानसाम्यम्, एकारस्य ओकारस्य च कण्ठस्थानाधिक्यादिति वाच्यम्। अत्र इकारस्य एकारः उकारस्य ओकारः इति यः आदेशः स्थानसाम्यादित्युच्यते तत्तु न सम्भवत्येव। कुतः? यतः तत्र एकारस्य ओकारस्य च नाम अनयोः उभयोः अपि चेता इत्यत्र यः एकारः विधीयते, स्तोता इत्यत्र च यः ओकारः विधीयते, तयोः अनयोः अकार नाम कण्ठस्थानात् नाम उच्चारणस्थानं वर्तते, तयोः उच्चारणस्थानं यद् वर्तते तत्र कण्ठस्य आधिक्यं वर्तते, कण्ठस्थानाधिक्यात् इति वाच्यं। नाम एवं न शङ्कनीयं, यद्यपि एतादृशः पक्षः अस्माभिः पूर्वं विचारितः, सत्यम् अनिष्टताः भवन्ति इति दृष्टं। भवत्येव इत्यादिषु प्रयोगेषु अपि सवर्णदीर्घः स्यात् इत्यादि आपत्तयः तत्र पूर्वं प्रकटिताः। यजुष्ये केषां भवत्येव तद्वान् इत्यादिषु अस्माभिः तत्र आपत्तयः प्रकटिताः, परन्तु ताद्धा अत्र न चिन्तनीयं। कुतः न चिन्तनीयं? तद् अग्रे कथयति। यावत् स्थानसाम्यस्य सावर्ण्यप्रयोजकत्वेपि, नाम अस्माभिः पूर्वं तु इदमेव सिद्धान्तितं यत् यावत् स्थानसाम्यमेव ग्राह्यं सावर्ण्यं कर्तुम्। अतः कथयति यावत् स्थानसाम्यस्य सावर्ण्यप्रयोजकत्वेपि आन्तरतम्यपरीक्षायां कथञ्चित् स्थानसाम्यस्यैव प्रयोजकत्वात् इति। नाम आन्तरतम्यापरीक्षा यत्र कर्तव्या वर्तते तत्र आन्तरतम्यापरीक्षा नाम सवर्णसंज्ञायाः विषये तु तत्र अस्तु वयं नाम पूर्णतया स्थानसाम्यमेव गृह्णीमः। यावत् स्थानसाम्यमेव तत्र सवर्णसंज्ञायां कर्तव्यायाम् अस्माभिः स्वीक्रियते, परन्तु तत्र उच्यते आन्तरतम्यपरीक्षायां कथञ्चित् स्थानसाम्यस्य एव प्रयोजकत्वात्। नाम एतादृशी आन्तरतम्यापरीक्षा यत्र क्रियमाणा भवति, आन्तरतम्यापरीक्षा नाम तदेव अस्य वर्णस्य स्थाने केन वर्णेन भाव्यम् इति एतादृशं यदा अस्माभिः विचिन्त्यमानं भवति तदा तादृश एषा आन्तरतम्यापरीक्षा एव अस्ति। का? नाम चि इत्यत्र इकारस्य स्थाने गुणः कृतः, तर्हि गुणवर्णेषु कः अस्य स्थाने आगच्छेत् इति चेत् सा काचित् आन्तरतम्यापरीक्षा, नाम आन्तर्यमादाय एव काचित् परीक्षा क्रियमाणा वर्तते, नाम सादृश्यम् आदाय एव सा काचित् परीक्षा क्रियमाणा अस्ति अत्र। तर्हि तादृशपरीक्षाकरणवेलायां कथञ्चित् स्थानसाम्यस्यैव प्रयोजकत्वात्, तर्हि तत्र स्थानसाम्यं यावत् स्थानसाम्यमपि लभ्येत इति नावलोक्यते। कथञ्चित् वा स्थानसाम्यं किञ्चित् वा लब्धम् अथवा पूर्णतया वा लब्धं, तत्र किञ्चित् वा स्थानसाम्यम् अस्ति यदि तर्हि तस्यापि तत्र ग्रहणं क्रियते इति तत्र उच्यते समाधानत्वेन। समीचीनम्। अतः सः अपि नियमः, कः नियमः? नाम
यावत् स्थानसाम्यमेव स्वीकर्तव्यं, यत्किञ्चित् स्थानसाम्यं न स्वीकर्तव्यम् इति यद् अस्माभिः तुल्यास्य प्रयत्नम् इत्यत्र व्याख्यादिषु पठितं, सः नियमः एतादृश आन्तरतम्यपरीक्षाकरणवेलायां नोपतिष्ठते, नाम सर्वत्र दृढतया नोपतिष्ठते। आम्, यत्र किमपि साक्षात् सावर्ण्यमादाय सवर्णदीर्घादिरूपं कार्यं यत्र कर्तव्यं वर्तते तत्र तु अस्माभिः निश्चयेन तत्र नाम यावत् स्थानसाम्यमेव ग्राह्यम्, अन्यथा तु तत्र उपायः न सम्भवति। तच्च सन्धिवेलायाम् अस्माभिः पठिष्यते एव। अपि च पूर्वमपि तत्र यावत् स्थानसाम्यं यदि न स्वीक्रियेत तर्हि काः काः अनिष्टताः अर्हन्ति भवितुम् इत्यपि अस्माभिः तत्र विस्तरेण पूर्वमपि चर्चितम् अस्ति एव। समीचीनम्। अग्रे किं कथयति तत् पश्यामः। व्याख्याता अत्र सूत्रे पूर्वसूत्रात् स्थाने ग्रहणम् अनुवर्तते। समीचीनं। प्राक्तनं सूत्रं किं वर्तते? प्राक्तनं सूत्रं वर्तते षष्ठी स्थाने योगा। इदं किं सूत्रं वर्तते? स्थानेन्तरतमः। समीचीनं। तर्हि अत्र प्राक्तनसूत्रात् किम् अनुवर्तते? स्थाने इति अनुवर्तते। तत्र स्थाने इत्यस्य कः अर्थः उक्तः? प्रसङ्गः। स्थानञ्च प्रसङ्गः, तस्य अस्माभिः विस्तरेण अर्थः दृष्टः एव। तर्हि अत्र सूत्रे पूर्वसूत्रात् स्थाने ग्रहणम् अनुवर्तते। कथयति किम्? एकदेशे स्वरितत्वप्रतिज्ञाबलात्, नाम तदेव क्वचित् एकदेशोऽप्यनुवर्तते। यद्यपि तत्र समस्तपदं वर्तते किं? स्थाने योगा। तर्हि समस्तपदस्य एकदेशः कथम् अनुवृत्तिं प्राप्नुयात् इति चेत् एकदेशे एव तत्र स्वरितत्वस्य अस्माभिः परिज्ञानं क्रियते। नाम स्थाने इति एव तत्र स्वरितत्वं भजते इति व्याख्यानात् अथवा परम्परया ज्ञायते। अतः क्वचिदेकदेशोऽप्यनुवर्तते इति परिभाषाबलात् तत्र सहयोगसन्निविष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः इति नियमस्य बाधः भवति। अतः क्वचिदेकदेशः अपि अनुवर्तते इति कृत्वा स्थाने योगा इति समस्तपदं यद्वर्तते तत्र तस्य समस्तपदस्य एकदेशः स्थाने इति अत्र अनुवर्तते। नाम तस्य अत्र अनुवर्तनं भवितुम् अर्हति, तस्य अनुवर्तनाय अत्र अवसरः अस्ति एव इति। अग्रे उच्यते तृतीयान्तञ्च विपरिणम्यते। नाम तच्च स्थाने इति यद्वर्तते तस्य तृतीयान्तेन विपरिणामः जायते इत्यर्थः। समीचीनम्। नाम इतः अयं विचारः यः आरब्धः वर्तते खलु, अत्र सूत्रे पूर्वसूत्रात् स्थाने ग्रहणम् अनुवर्तते इति। इदानीम् एषा या परिभाषा अस्ति अस्माकं, यत्रानेकविधमान्तर्यं तत्र स्थानतान्तर्यं बलीयः इति परिभाषा कीदृशी परिभाषा वर्तते? सूत्रात्मिका परिभाषा तु एषा नास्ति। तर्हि अस्माभिः अन्ये परिभाषायाः प्रकाराः पूर्वं श्रुताः किल। नाम ज्ञापकपरिभाषा, सूत्रपरिभाषा भवन्ति, ज्ञापकपरिभाषाः भवन्ति, वाचनिकपरिभाषाः भवन्ति, इत्यादयः परिभाषाः भवन्ति इति श्रुतं किल। तर्हि एषा परिभाषा कथं लब्धा? नाम कथम् एषा परिभाषा सूत्रकारेण एव ज्ञापिता वा, अथवा लोकन्यायसिद्धा परिभाषा वर्तते वा, अथवा किमपि वचनं कीदृशम् एतद् वचनम् अस्ति? अतः कीदृशी एषा परिभाषा वर्तते? ज्ञापकपरिभाषा अस्ति वा, लोकन्यायसिद्धपरिभाषा वर्तते वा, अथवा वाचनिकीपरिभाषा वर्तते वा, तद्विषये अत्र इदानीं विचारः प्रचलति। नाम कथम् एषा परिभाषा लब्धा इति तत्र सः विचारः इदानीम् इतः आरब्धः वर्तते। अत्र सूत्रे पूर्वसूत्रात् स्थाने ग्रहणम् अनुवर्तते। समीचीनं। क्व स्थानेन्तरतमः इति सूत्रे, नाम तत्र यद्यपि स्थाने एकं पूर्वमेव वर्तते वा न वा, स्थाने एकं पूर्वमेव वर्तते एकं पदं स्थाने अन्तरतमः, परन्तु पूर्वसूत्रात् स्थाने इति अनुवर्तते। कुतः? एकदेशे स्वरितत्वप्रतिज्ञाबलात् अस्मिन् विषये उक्तमेव। कथ्यते तृतीयान्तञ्च विपरिणम्यते। नाम स्थाने इति यत् पूर्वं स्थाने योगा इत्यस्य पदस्य, षष्ठी स्थाने योगा इत्यत्र स्थाने योगा इत्यस्य पदस्य एकदेशः यः वर्तते स्थाने, सः एकदेशः अत्र तृतीयान्ततया विपरिणम्य
आयाति, नाम विपरिणामं सम्प्राप्य आगच्छति। अतः तृतीयान्तञ्च विपरिणम्यते इत्युच्यते। समीचीनम्। अग्रे कथ्यते अनुवर्त्यमानश्चायं स्थानशब्दः। नाम यः स्थाने योगा, षष्ठीस्थाने योगा इत्यस्य स्थानेन इति तृतीयान्तं यद् अत्र लभ्यमानं वर्तते तदर्थम् उच्यते। किम् अनुवर्त्यमानश्चायं स्थानशब्दः पूर्वसूत्रे प्रसङ्गपरः, नाम पूर्वसूत्रे प्रसङ्गपरोऽपि अत्र नाम को स्थानेन्तरतमः इति सूत्रे पूर्वं तस्य अर्थः कः? स्थानञ्च प्रसङ्गः इत्युक्तं। परन्तु तत्र प्रसङ्गपरः वर्तते, तत्र प्रसङ्गपरोऽपि अत्र, नाम तत्र प्रसङ्गार्थकः सन्नपि अत्र ताल्वादि अन्यतमस्थानपरः, नाम अत्र ताल्वादि अन्यतमस्थानपरः सः स्वीक्रियते। अत्र तस्य प्रसङ्गार्थः न स्वीक्रियते। अनुवृत्तस्य पदस्य अत्र ताल्वादिस्थानशब्दः, ताल्वादिस्थानार्थः एव अत्र, ताल्वादिस्थानपरकः अर्थः एव तस्य स्थानशब्दस्य स्वीक्रियते। यत् प्राक्सूत्रात् अस्माभिः अत्र स्थानशब्दः अनुवृत्त्या तृतीयान्ततया च स्वीक्रियते। कुतः कथयति? शब्दाधिकाराश्रयणात् इति, नाम शब्दगत अधिकारविशेषः, नाम शब्दशक्ति अधिकारविशेषबलात् तस्य आश्रयेण स्वीकाराच्च। समीचीनम्। नाम शब्दाधिकाराश्रयणं नाम अत्र, नाम तत्र प्रसङ्गार्थे प्रयुक्तः, अत्र ताल्वादिस्थानार्थे प्रयुक्तः इति चेत् तस्य उभयत्रापि अर्थप्रकटने अधिकारविशेषः अथवा क्षमताविशेषः वर्तते कस्य? स्थानशब्दस्य। परन्तु तस्य अर्थद्वये अपि कः अर्थः अस्माभिः शास्त्रस्य अन्वाख्यानदृष्ट्या साधुत्वप्रतिपादनदृष्ट्या कः अर्थः स्वीकर्तव्यः इति चेत् तत्र विद्यमानस्य युक्तियुक्तस्य एव अर्थस्य वयम् अत्र आश्रयणं ग्रहणं वा कुर्मः इत्यर्थः। समीचीनम्। कथयति अन्तरतमः इत्यपि तेन सम्बध्यते, नाम स्थानेन्तरतमः इत्यत्र अन्तरतमः इति यदुक्तं तद् तेन सम्बध्यते। तेन केन सम्बध्यते? गतसूत्रात् स्थाने इति तृतीयान्ततया यत् स्वीक्रियते ताल्वादिस्थानरूपेण, अतः तदपि तेन सम्बध्यते, तस्य तेन सह सम्बन्धः भवति इत्यर्थः। ततश्च किं तद् कथयति? ततश्च स्थानेन अन्तरतमः इति वाक्यान्तरं सम्पद्यते। नाम स्थानकृत आन्तर्यात्, स्थानतः आन्तरतम्ये गम्यमाने तत्र अन्तरतमः, नाम स्थानेन अन्तरतमः इति वाक्यान्तरं सम्पद्यते इति। अग्रे कथयति सतिसम्भवे ताल्वादिस्थानतः एव अन्तरतमः भवति इत्यर्थः। ततश्च यत्रानेकविधमान्तर्यं तत्र स्थानतः एव आन्तर्यं बलीयः इति भवति, नाम एषा परिभाषा ज्ञापिता भवति। अतः वस्तुतः स्थानेन्तरतमः इत्यस्मिन् सूत्रे सतिस्थाने इति, नाम स्थाने इत्यस्य शब्दस्य सत्यपि गतसूत्रात् स्थाने इत्यस्य अनुवर्तनद्वारा, नाम स्थाने इत्यस्य अनुवृत्तिः गतसूत्रात् स्वीकर्तुं शक्यते स्म खलु। अतः स्थाने इत्यस्य अत्र अर्थः स्थाने इति पदस्य अत्र पाठः किमर्थः कर्तव्यः? अतः तत्र सत्यं गतसूत्रात् स्वीकर्तुं शक्यते, परन्तु गतसूत्रात् नाम अत्र स्थाने इति पदं यदि पठ्यते तथापि अत्र गतसूत्रात् स्थानेन इत्यस्य अनुवृत्तिः स्वीक्रियते। तद् अनुवृत्तिवशात् अत्र एकः नूतनः नियमः विवक्षितः भवति सूत्रकारस्य। सः नियमः यत्रानेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इति भवति। अतः वस्तुतः पाणिनेः स्थानेन्तरतमः इत्यत्र स्थाने इति यत् पदग्रहणं कृतं वर्तते तस्य पदग्रहणस्य तत्पदग्रहणमेव अत्र अस्याः परिभाषायाः ज्ञापकं भवति। कस्याः? यत्रानेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः। कुतः? यतः गतसूत्रादेव स्थाने इत्यस्य अनुवर्तनं भवितुम् अर्हति स्म खलु। तथापि अत्र स्थाने इति ग्रहणं कृतं तेन ज्ञायते यत् गतसूत्रात् स्थानेन इति अत्र आगच्छति, तत् अन्तरतमः इत्यनेन सह सम्बध्यते। अतः तत्र अयमर्थः लभ्यते यत् यत्र अनेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं
आन्तर्यं बलीयः इति। तेन चेता स्तोता अपि च सुधी उपास्यः सुध्युपास्यः इत्यादिषु सर्वत्रापि तत्र अनेकविधे आन्तर्ये प्राप्ते सति स्थानतः एव यदान्तर्यं भवति तस्य एव आन्तर्यस्य बलीयस्त्वं भवति इति कश्चन तत्र अर्थः निर्धारितः भवति इति तत्र परिभाषा एषा ज्ञापकपरिभाषा भवति। नाम अत्र स्थाने ग्रहणमेव ज्ञापकं भवति इति कृत्वा अनेन ज्ञापकेन एषा परिभाषा उत्पन्ना भवति इति काचिद् युक्तिः अत्र दर्श्यते। समीचीनम् इति एतावत्पर्यन्तं यः कृतः विचारः अत्र सूत्रे पूर्वसूत्रात् इति पङ्क्तितः आरभ्य तत्र स्थानत एव आन्तर्यं बलीयः इति भवति इति एतावत्पर्यन्तं सः विचारः, नाम एषा परिभाषा कीदृशी परिभाषा वर्तते, ज्ञापकसिद्धपरिभाषा वर्तते वा अथवा लोकन्यायसिद्धपरिभाषा वर्तते वा इति चेत् अस्माभिः दृष्टं पाणिनेः अतिरिक्तेन वचनेन एव एषा परिभाषा अत्र ज्ञाप्यमाना अस्ति। समीचीनम्। एवञ्च एतावान् विषयः अस्ति स्थानेन्तरतमः इति परिभाषास्थः। किञ्च अस्माभिः संज्ञाप्रकरणे या विशिष्टा तत्र पङ्क्तिः पठिता आसीत्, नाम बाह्यप्रयत्नास्तु यद्यपि सवर्णसंज्ञायाम् अनुपयुक्ताः तथापि आन्तरतम्यपरीक्षायाम् उपयोक्ष्यन्ते इति बोध्यम् इति तस्याः पङ्क्तेः अपि अत्र स्पष्टीकरणम् अस्माभिः कृतम्। एवञ्च विशिष्टाः व्यवस्थाः तत्र दृष्टाः। तत्र 4 आन्तर्याणि नाम सादृश्यानि तत्र अस्माभिः दृष्टानि, चतुर्विधम् आन्तर्यं तत्र दृष्टं। तेन कथं शब्दानां मर्यादा अथवा शब्दानुशासनं यद् इदं वर्तते तेन शब्दानां तत्र अन्वाख्यानं क्रियते इति दृष्टम्। एतेषां च अग्रिमेषु प्रकरणेषु नितान्तं तत्र अपेक्षा भविष्यति। अतः एते अंशाः अस्माभिः बुद्धौ स्थापनीयाः। समीचीनम्। इदानीम् अग्रे अस्माभिः प्रवेष्टव्यं वर्तते अग्रिमं सूत्रम्। अग्रिमं सूत्रं भवति तस्मिन् इति निर्दिष्टे पूर्वस्य इति। प्रथमाध्यायस्य तत्र प्रथमपादस्य 6तमं सूत्रम् इदं भवति। पदच्छेदः द्रष्टव्यः। तस्मिन् इति सप्तमी विभक्तेः एकवचनम् अस्ति। इति अव्ययम् अस्ति। निर्दिष्टे इति सप्तमी विभक्तेः एकवचनम् अस्ति। पूर्वस्य इत्यपि षष्ठीविभक्तेः एकवचनान्तम् अस्ति। अस्तु, पदच्छेदः दृष्टः। इदानीं पदगतानि नाम सूत्रगतानि यानि पदानि सन्ति तेषाम् अर्थः परस्परम् अन्वयः च कथं वर्तते तद् द्रष्टव्यम् अस्ति। तदर्थम् अनुसर्तव्या अस्माभिः व्याख्या। किं कथयति व्याख्याता इति पश्यामः। तस्मिन् इति निर्दिष्टे अग्रे कथयति इको यणचि इत्यत्र अचि इकः यण् अचि परतः इकः यण् स्यात् इति अवगतं। नाम इदानीं सूत्रार्थं प्रति प्राप्तुं काञ्चित् अवतरणिकां कथयन्नस्ति एषः कः व्याख्याता। अतः अस्माभिः श्रोतव्यम् अथवा ज्ञातुं यत्नः कर्तव्यः। कुतः? यतः इको यणचि इति सूत्रं सामान्येन वयं जानीमः। दध्यत्र सुध्युपास्यः इत्यादीनि उदाहरणानि अस्माभिः मुहुः नाम पुनः एतावत्पर्यन्तं श्रुतानि एव वर्तन्ते। अतः यान् विचारान् व्याख्याता कथयन्नस्ति तान् विचारान् अधुना शृणुमः। किं कथयति? इको यणचि इत्यत्र अचि इकः यण् स्यात् इति अवगतम्।
नाम षष्ठीस्थाने योगः इति परिभाषा पठिता, अतः स्थानेन्तरतमः इत्यपि पठितम्, अतः इकः स्थाने यण् भवति इति अवगतम्। तत्र कथयति, तत्र अचः वर्णान्तराधिकरणत्वं न सम्भवति इति सति सप्तमी आश्रयणीया इत्युच्यते। नाम कस्यचित् अन्यस्य वर्णस्य अधिकरणत्वं न भवति। अचि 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 इति उच्यते खलु। अचि इत्यत्र सप्तमी तत्र श्रूयमाणा वर्तते। नाम अचः वर्णान्तराधिकरणत्वम्, एवं किल। नाम एतद् सूत्रं यद् वर्तते, अस्य सूत्रस्य आरम्भः किमर्थः क्रियमाणः वर्तते, अत्र केचन अतीव महत्त्वपूर्णाः विचाराः उक्ताः वर्तन्ते। नाम अचि अचि नाम लोके वयं सप्तमीम्याम्, अस्याः पङ्क्तेः व्याख्यानादपि पूर्वम् अहं किञ्चित् अत्र वक्तुम् इच्छामि। लोके वयं सप्तमीं शृणुमः, तेन किम् अवगम्यते? यथा एकं वाक्यं कथयामि। पुरुषः आसन्दे उपविशति। आसन्दे इत्यत्र सप्तमी वर्तते किल। तर्हि आसन्दः यः वर्तते तस्य अधिकरणत्वं भवति। अधिकरणत्वं नाम आधारत्वं भवति। अतः वयम् अवगच्छामः, आम् अत्र सप्तमी वर्तते, अतः सप्तम्याः अर्थः वर्तते अधिकरणम् अर्थात् आधारः, अतः तत्र सप्तमी श्रूयते। वस्तुतः सः आधारत्वात् तस्य अधिकरणत्वम्, आधारोऽधिकरणम् इति भवद्भिः श्रुतं स्यादेव। आधारत्वात् तस्य अधिकरणत्वं वर्तते, अधिकरणत्वम् अस्ति इति कृत्वा तत्र वयं जानीमः, नाम एषः अध्यापकः, नाम आसन्दे अध्यापकः उपविशति इति वाक्यं श्रुत्वा अस्माकं ज्ञानं भवति यत् अध्यापकः आसन्दे वर्तते, नाम आसन्दाख्ये अधिकरणे अध्यापकः वर्तते, नाम आसन्दस्य तत्र अधिकरणत्वं सम्भवति इति। एतावता अस्माभिः लोके व्यवह्रियमाणा या सप्तमी, तस्याः अर्थः तथा खलु ज्ञायते। तर्हि अत्र किं कथयन्नस्ति पश्यन्तु। इको यणचि इत्यत्र अचि इकः यण् स्यात् इति अवगतं। तदनन्तरं किं कथयति, नाम अचि इकः यण् स्यात्, इकः स्थाने यण् भवति इति तु अवगतं, परन्तु अचि इति या सप्तमी अस्ति तस्याः अर्थः कः? तस्याः अर्थः न ज्ञातः इतोपि। यद्यपि वयं सामान्येन जानीमः, परन्तु शास्त्रक्रमानुसारेण सप्तम्याः अर्थः कः इति तु इतोपि स्पष्टः न जातः वर्तते खलु। अचिपरतः नाम अच् परे यदा भवति इति तु अस्माकं पूर्वज्ञानसंस्कारः, अथवा कुतश्चित् श्रुतं कुतश्चित् ज्ञातं पूर्वं पठितं, तत् अतः वयं जानीमः अच् परे भवति, अतः दध्यत्र इत्यत्र इकारस्य स्थाने य इति वर्णः भवति। परन्तु तत्र अच् परे भवति एतादृशः अर्थः कथं स्वीकृतः भवति? तत्र तन्निमित्तं नाम सः अर्थः कथं स्वीकृतः भवति, केन स्वीकृतः भवति, कया परिभाषया स्वीकृतः भवति, केन नियमेन स्वीकृतः भवति, सः विषयः अत्र चर्चनीयः वर्तते। तस्य अवतरणिकायाम् इदं सर्वमत्र विचार्यमाणं वर्तते। कथयति, तत्र अचः वर्णान्तराधिकरणत्वं न सम्भवति, नाम अचि सप्तमी श्रूयते। यथा आसन्दे उपविशति इतिवत् अचि नाम आसन्दे इत्यत्र यथा तत्र सप्तमी वर्तते, तत्र अधिकरणसप्तमी सा वर्तते, तद्वत् अत्रापि इको यणचि, इकः यण् अचि इत्यत्र अचः नाम अचि यः वर्तते तस्य अचः वर्णान्तरस्य अधिकरणत्वं न सम्भवति। यथा आसन्दः वर्तते, आसन्दः वस्त्वन्तरस्य अथवा पदार्थान्तरस्य अधिकरणं भवति, अथवा पदार्थान्तरस्य अधिकरणत्वं भवति। कस्य? आसन्दस्य। आसन्दे उपविशति, आसन्दः अधिकरणं, तत्र उपविशति कः? कश्चन जनः, अध्यापकः वा अथवा यः कोऽपि। एवमेव अन्यत्रापि स्वीकर्तुं शक्नुमः। उत्पीठिकायां टिप्पणीपुस्तिका अस्ति, एवं रीत्या किमपि वयं यदि उदाहरणं स्वीकुर्मः तर्हि तत्र उत्पीठिकायाम् इति सप्तमी स्वीक्रियते। उत्पीठिका या वर्तते तस्याः अधिकरणत्वं वर्तते, नाम अधिकरणं सा वर्तते, अत एव अधिकरणत्वात् तत्र सप्तमी विभक्तिः भवति खलु। अतः तत्र
नाम पदार्थान्तरस्य अधिकरणत्वं तत्र उत्पीठिकायाः सम्भवति। नाम टिप्पणीपुस्तिका या वर्तते आधेयरूपा, तस्याः आधेयरूपायाः टिप्पणीपुस्तिकायाः अधिकरणत्वम् उत्पीठिकायाः भवति। एवमेव आसन्दे उपविशति, आसन्दे अध्यापकः उपविशति इत्यादिषु अपि तद्वत्। परन्तु तथा वर्णेषु न भवति खलु, न वा? अचः वर्णान्तराधिकरणत्वं सम्भवति वा? न सम्भवति खलु। एकः अच् अस्ति, उदाहरणाय अकारः अस्ति, तस्य अकारस्य उपरि किमपि वर्णान्तरमागत्य उपविशति वा? न खलु। तथा वयं पश्यामः वा? न। वर्णानां सह धर्मः एव नास्ति। आं, लेखनपरिपाट्यां कदाचित् रेफः, अर्धरेफः यः भवति, नाम हल्लरूपः रेफः, सः उपरि गच्छति, परन्तु तत्र उपरि सः तु लेखनपरिपाटी। वस्तुतः पश्यामः यदि, तर्हि तस्य परत्वेनैव परिगणनं भवति, उपरित्वेन परिगणनं न भवति, परत्वेन एव परिगणनं भवति। यथा मूर्च्छा इति शब्दं स्वीकुर्मः, तर्हि द्रष्टुं सः रेफः उपरि भासते, परन्तु यदा आनुपूर्वी वक्तव्या तदा म उ ऋ च छ आ एवमेव वदामः। तत्र म उ र तत्र उकारात् परः रेफः, न तु उकारस्य उपरि रेफः, अथवा छ इत्यस्य उपरि रेफः इति न उच्यते। अतः सा तु लेखनपरिपाटी। वस्तुतः कस्यचित् वर्णस्य उपरि आगत्य वर्णान्तरं न तिष्ठति। अर्थात् कस्यचित् वर्णस्य वयम् आधारत्वम् अथवा अधिकरणत्वं मत्वा तत्र वर्णान्तरम् आधेयरूपेण स्थापयामः इति न भवति कदापि। भवति वा? न भवति, न सम्भवत्येव तथा। अतः कथयति एषः किं, तत्र अचः वर्णान्तराधिकरणत्वं, नाम वर्णान्तरस्य, नाम अन्यस्य कस्यचित् वर्णस्य अधिकरणत्वं न सम्भवति इति। सतिसप्तमी आश्रयणीया। अतः अत्र किं कर्तव्यं? सतिसप्तमी आश्रयणीया इत्यर्थः। सतिसप्तम्याः उदाहरणानि कथयामि। यथा बुभुक्षायां सत्यां भोजनं ददातु, सति मेघे वृष्टिः भवति, आगते मयि कुतः लज्जते इति गीतं प्रसिद्धमस्ति खलु। एवमेव एतादृशानि उदाहरणानि बहूनि भवन्ति। आम्, केन सूत्रेण भवति, कथं भवति इत्यादि सर्वं वयं विभक्त्यर्थप्रकरणे ज्ञास्यामः। समीचीनम्। एवं तर्हि अत्र कस्यचित्, नाम अचि, इको यणचि इत्यादौ अथवा यत्र कुत्रापि सप्तमी श्रूयमाणा वर्तते शास्त्रे, तत्र तस्याः सप्तम्याः, नाम वर्णानां विषये, विशिष्य अत्र अचां विषये अचाम् अधिकरणत्वं न भवति। कुतः? यतः तत्र आधेयत्वेन वर्णान्तरं किमपि आगत्य न तिष्ठति। कस्मिंश्चित् वर्णे अथवा कस्यचित् वर्णस्य उपरि, यथा लोके दृश्यते, यथा आसन्दे अध्यापकः अथवा उत्पीठिकायां पुस्तकम् इत्यादि यथा दृश्यते, तथा वर्णविषये न सम्भवति। अतः अधिकरणत्वं तु अत्र सप्तम्याः सुतरां स्वीकर्तुं न शक्यते। क्व? इको यणचि इत्यादिषु। तर्हि किमुच्यते? तर्हि सतिसप्तमी आश्रयणीया, न वा? सतिसप्तम्याः तत्र आश्रयणं कर्तव्यं। तस्य उदाहरणानि मया कानिचन भवतां पुरतः उक्तानि एव। तर्हि सतिसप्तमी यदि आश्रीयते तर्हि कः अर्थः? अचि सति इकः यणः स्यात् इति अग्रे कथयन् अस्ति। अचि सति इकः यणः स्यात् इत्यर्थः। नाम सतिसप्तमी नाम तत्र कस्यचित् पदार्थस्य विद्यमानता यदा गम्यमाना भवति क्वचित्, तां विद्यमानतां वक्तुं या सप्तमी उच्यते सा सप्तमी सतिसप्तमी इति। समीचीनम्। एवं तर्हि अर्थः कः स्यात्? अचि सति इकः यणः स्यात् इति अर्थः स्यात्। तर्हि एतेन किम् अवगम्यते? नाम सति अचि, नाम अचि अचः, नाम अचि विद्यमाने सति इकः स्थाने यणः स्यात्। तर्हि अयमर्थः न स्यात् यत् अचः अच परः एव अपेक्षितः, पूर्वः एव अपेक्षितः, व्यवहितः अपेक्षितः, अव्यवहितः अपेक्षितः इति अर्थः न स्यात्। तर्हि तु केवलः अच अपेक्षितः, सः क्वापि भवतु। अतः कथयति अग्रे, तत्र व्यवहिते अव्यवहिते च इकः यण् प्राप्तः यदि
सति सप्तमी अत्र स्वीक्रियेत क्व इको यणचि अचि इति सप्तमी श्रवणेन अस्तु अधिकरणत्वं न सम्भवति अतः अधिकरणसप्तमी न एषा अस्तु तर्हि सति सप्तमी एषा अस्ति यदि इति उच्येत तर्हि व्यवहिते अव्यवहिते च इकः यण प्राप्तः। एतावता तु अस्माभिः किं कृतं दधि अत्र इत्यवस्थायाम् एवं खलु तत्र इको यणचित्यनेन सूत्रेण दधि इत्यत्र धकारोत्तरवर्ती यः इकारः अस्ति तस्य इकारस्य स्थाने यण् विहितः एवं खलु। अतः दध् य अत्र दध्यत्र इति निर्मामः तत्र इकारस्य स्थाने यण् कुतः सञ्जातः यतः ततः परतः नाम ततः परे अव्यवहितः एव अच् अपेक्षितः मध्ये किमपि नापेक्षितं नाम अस्य दधि इत्यस्य इकारस्य अत्र इत्यस्य अकारस्य च मध्ये वर्णान्तरं किमपि नापेक्षितम् अन्यः वर्णः यः कोऽपि नापेक्षितः अव्यवधानमेव अपेक्षितं मध्ये व्यवधानं नापेक्षितं। परन्तु सति सप्तमी यदि उच्येत तर्हि तु व्यवधानं वा अव्यवधानं वा इति तु विषयः एव समाप्तः भवति। तर्हि तु तर्हि सूत्रार्थः कथम् अव्यवहिते व्यवहिते अव्यवहिते च इकः यण् प्राप्तः। तेन किं स्यात् तर्हि यदि सतिसप्तम्याः आश्रयणेन व्यवहिते वा अव्यवहिते वा इकः यण् स्यात् इति अर्थः यदि लब्धः तर्हि किं स्यात् तर्हि अग्रे वदन्नस्ति किं स्यात् इति। ततश्च समिधम् इत्यत्र समिध इति शब्दस्य द्वितीया विभक्तेः एकवचने प्रयोगः भवति समिधम् इति। समिधम् इत्यत्र धकार व्यवहिते अकारे सत्यपि अतः समिधम् इत्यत्र किं कथयति तथा सति न ततश्च समिधम् इत्यत्र धकार व्यवहिते अकारे सत्यपि समीचीनं। समिधं पश्यन्तु इक् इक् समिधम् इत्यत्र इक् क्व वर्तते नाम इकारः क्व वर्तते इति चेत् सकारात् परः अस्ति अकारः तदनन्तरमस्ति मकारः मकारानन्तरं वर्तते कः इकारः इक्। तर्हि ततः परः अच् नास्ति परन्तु ततः परः कः अस्ति धकारः अस्ति धकारात् परः अच् अस्ति कः अकारः तद् कथयन् अस्ति किं धकारव्यवहिते अकारे सत्यपि एवं खलु। यतः इदानीम् अस्माभिः का सप्तमी आश्रिता वर्तते सति सप्तमी आश्रिता वर्तते। सति सप्तमी नाम अकारे सति नाम अचि सति इत्यर्थः सः अच् तर्हि व्यवहितो वा भवतु अव्यवहितो वा भवतु अतः कथयति अकारे सत्यपि मकारात् इकारस्य यण् स्यात् वा न वा नाम समिधि इत्यत्र मकारोत्तरवर्ती यः इकारः वर्तते तस्य यण् स्यात् तर्हि किं स्यात् समयधम् समयधम् पुनः लोपविवर्वलित्यनेन यकारस्य लोपः तर्हि किं स्यात् समधम् तर्हि किं स्यात् समधम् अपि च मकारस्यापि तत्र किम् अनुस्वारादिकं भवेत् खलु न भवेत् यत् पदान्ते नास्ति अतः समधम् इति स्यात् अनिष्टप्रयोगः स्यात्। प्रयोगः कः अपेक्षितः समिधम् इत्येव अपेक्षितः। तर्हि सतिसप्तम्याः आश्रयणे एषः एकः दोषः। अग्रे किं कथयति तथा अचि सति पूर्वस्य परस्य वा इकः यण् प्राप्तः इत्यपि अर्थः भविष्यति। नाम अचि सति तत्र अच् परतः एव अपेक्षितः इति नास्ति खलु। अचि सति पूर्वस्य परस्य वा इकः यण् प्राप्तः पूर्वस्य एव यण् भवतु इति नास्ति। तर्हि तत्र अचि यदि पूर्वतः वर्तते ततः परे विद्यमानस्यापि परस्यापि यण् प्राप्तः भवति यथा पश्यतु कथयति। ततश्च नाम एतादृशः अर्थः अपि लप्स्यते यदि सति सप्तमी स्वीक्रियेत। कीदृशः अर्थः अचि सति पूर्वस्य परस्य वा इकः यण् प्राप्तः भवति इति। तर्हि कथयति तेन किं स्यात् तेन एतत् स्यात् किं स्यात् तत् कथयति। ततश्च दध्युदकम् इत्यत्र इकारे अचि दधि उदकम् इति स्थितिः भवति। वस्तुतः प्रयोगः तु कः साधनीयः अस्ति दध्युदकम् इति परन्तु स्थितिः का तत्र दधि उदकम् इत्यवस्थायाम् इकारे अचि। तर्हि इदानीं यः अच् वर्तते सः अच् इदानीं पूर्वं विद्यमानः स्वीक्रियते। दधि इत्यत्र धकारोत्तरवर्ती इकारः स्वीक्रियते। इक् कः स्वीक्रियते इक् स्वीक्रियते उदकम् इत्यस्य उकारः एवं खलु। अतः इकारे अचि उकारस्य परस्यापि इकः यण् स्यात् नाम परतः विद्यमानः यः इक् तस्यापि यण् स्यात्। तथा यदि तर्हि तु दधि
उ स्थाने उदकम् इत्यस्य उकारस्य व इति दधि उदकम् इति स्यात्। तर्हि प्रयोगः कः स्यात्? दधिवुदकम् इति अनिष्टः प्रयोगः स्यात्। प्रयोगस्तु कः अपेक्षितः? दध्युदकम् इत्येव अपेक्षितः। अतः उक्तं नाम सति सप्तम्याश्रयणे एषः द्वितीयः दोषः आगच्छति। अग्रे कथयति तत्र अव्यवहितः एव अचि भवति न व्यवहिते। नाम अर्थः एषः अपेक्षितः। कः अपेक्षितः? नाम अच् कीदृशः अपेक्षितः? अव्यवहितः एव अपेक्षितः। अतः नाम समिधम् इत्यादिषु या अव्यवस्था अस्ति सा या अव्यवस्था जायमाना अस्ति सा अव्यवस्था नापेक्षिता। अतः अव्यवहिते एव अचि भवति। कः? यण् भवति। न व्यवहिते, व्यवहिते सति यण् न भवति। अपि च अग्रे पूर्वस्य एव भवति, न तु परस्य। अपि च पूर्वस्य एव तत्र इकः स्थाने यण् भवति, न तु परतः विद्यमानस्य दध्युदकम् इत्यत्र उकारस्यापि यण् भवति इति एतादृशसूत्रार्थं कथयति। इति एतदर्थम् इदम् आरभ्यते। नाम एतादृशः सूत्रार्थः तत्र लब्धः भवतु। एतदर्थं किम् आरभ्यते? तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रम् आरभ्यते इत्यर्थः। समीचीनम्। इति अवतरणिका अस्माभिः अस्मिन् पाठे तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्य सूत्रस्य पठिता श्रुता। किमर्थम् इदं सूत्रम् अपेक्षितम् इति अंशाः अत्र स्फुटीकृताः व्याख्यात्रा। इदानीम् अग्रे सूत्रस्य व्याख्यानं करिष्यते। सूत्रस्य पदच्छेदादिकं तत्र पदार्थादिकं सर्वं व्याख्यात्रा अपि वक्ष्यते। तद्वयं दृष्ट्वा सूत्रार्थप्रपञ्चे अत्र द्रक्ष्यामः। नाम सूत्रस्य अर्थम् अवगच्छामः। अत्र विद्यमानं समग्रमपि विषयं पठिष्यामः। अद्यतनपाठस्य तु अत्रैव उपसंहरणं क्रियते। इतः अग्रे तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रस्थः विशेषः द्रक्ष्यते। मङ्गलं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च परिभाषाप्रकरणस्य एषः 11 पाठः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।